खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोधतनुर्यजूंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामितरणिम् तनुवाङ्मनोभि ब्रह्मेन्द्रपूर्वकसुरैर्मुतमर्जितं च सृष्टिप्रमोचनविनिग्रहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशेक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानो प्रातःकाले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात् यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमणादिरूपम् दारिद्र्यदुःखक्षयकारणञ्च पुना तु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवगणैः विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवौ प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं ज्ञानघनं त्वगम्यम् त्रैलोक्यपूज्यं त्रिगुणात्मरूपम् समस्ततेजोमय पुना तु मां तत्सपितुर्वरेण्यम् यन्मण्डलं गूढमतिप्रबोधम् धर्मस्य वृद्धिं कुरुते जनानाम् यत्सर्वपापक्षयकारणं च पुना तु मां तत्सवितुर्वरेण्यम् यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुस्सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्घा पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिहमर्चलोके यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं विश्वसृजां प्रसिद्धा मुत्पत्तिरक्षा प्रलयप्रगल्भम् यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वगतस्य विष्णो रात्मा विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपधानुगम्यौ पुनातु मां तत्सर्वितुर्वरेण्यम् यन्मण्डलं देवविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदस्मरन्ति पुरातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदोपगीतौ यद्योगिनां योगपदानुगम्यम् तत्सर्ववेदौ प्रणमामि सूर्यौ पुनातु मां तत्सवितुर्वरेण्यम् मण्डलाष्टतुयं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सर्वलोके मही प्रातः स्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोधतनुर्यजूंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामितरणिं तनुवाङ्मनोभि ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्जितं च सृष्टिप्रमोचनविनिग्रहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशेक्तिम् पापौघत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानो प्रातःकाले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात् यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमणादिरूपम् दारिद्र्यदुःखक्षयकारणञ्च पुना तु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवगणैः सुपूजितम् विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यौ पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु माम् तत् सवितुर्वरेण्यम् यन्मण्डलं गूढमतिप्रबोधम् धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुना तु तत्सवितुर्वरेण्यम् यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुस्सामसु सम्प्रगीतम् प्रकाशितं येन च ये भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्घा पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनेषु पूजितम् ज्योतिश्च कुर्यादिहमर्चलोके यत्कालकल्पक्षयकारणौ च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं विश्वसृजां प्रसिद्धामुत्पत्तिरक्षाप्रलयप्रगल्भम् यस्मिन् जगत् संहरतेऽखिलं च पुना तु तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वगतस्य विष्णो रात्मा परं धामविशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपधानुगम्यौ पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदस्मरन्ति पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदोपगीतौ यद्योगिनां योगपदानुगम्यम् तत्सर्ववेदं प्रणमामि सूर्यौ पुनातु मां तत्सवितुर्वरेण्यम् मण्डलाष्टतुयं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सर्वलोके महीयते तस्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोधतनुर्यजूंषि सामानि किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामितरणिं तनुवाङ्मनोभि ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्जितं च सृष्टिप्रमोचनविनिग्रहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशेक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानो प्रातःकाले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात् यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमणादिरूपम् दारिद्र्यदुःखक्षयकारणञ्च पुना तु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवगणैः विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवौ प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपम् समस्ततेजोमय पुना तु मां तत्सवितुर्वरेण्यम् यन्मण्डलं गूढमतिप्रबोधम् धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुस्सामसु सम्प्रगीतम् प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ती गायन्ति यच्चारणसिद्धसङ्घा यद्योगिनो योगजुषां च सङ्घा पुना मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनेषु पूजितम् ज्योतिश्च कुर्यादिहमर्चलोके यत्कालकल्पक्षयकारणं च पुना तु मां तत्सवितुर्वरेण्यम् यन्मण्डलं विश्वसृजां प्रसिद्धामुत्पत्तिरक्षाप्रलयप्रगल्भम् यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वगतस्य विष्णो रात्मा परं धामविशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपधानुगम्यौ पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदस्मरन्ति पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपदानुगम्यम् तत्सर्ववेदौ प्रणमामि सूर्यौ पुनातु मां तत्सवितुर्वरेण्यम् मण्डलाष्टतुयं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सर्वलोके महीयते